ॐ ऐं ह्रीं हनुमते रामदूताय त्र्यम्बकं मारुतिनन्दनाय श्रीरुद्रवीराय सर्वलोकदेवाय नमोऽस्तु ते। ॐ ऐं ह्रीं हनुमते रामदूताय त्र्यम्बकं मारुतिनन्दनाय श्रीरुद्रवीराय सर्वलोकदेवाय नमोऽस्तु ते। ॐ ऐं ह्रीं हनुमते रामदूताय त्र्यम्बकं मारुतिनन्दनाय श्रीरुद्रवीराय सर्वलोकदेवाय नमोऽस्तु ते। ॐ ऐं ह्रीं हनुमते रामदूताय त्र्यम्बकं मारुतिनन्दनाय श्रीरुद्रवीराय सर्वलोकदेवाय नमोऽस्तु ते। रामदूताय त्र्यम्बकं मारुतिनन्दनाय श्रीरुद्रवीराय सर्वलोकदेवाय नमोऽस्तु ते। ॐ ऐं ह्रीं हनुमते रामदूताय त्र्यम्बकं मारुतिनन्दनाय श्रीरुद्रवीराय सर्वलोकदेवाय नमोऽस्तु ते। ॐ ऐं ह्रीं हनुमते रामदूताय त्र्यम्बकं मारुतिनन्दनाय श्रीरुद्रवीराय सर्वलोकदेवाय नमोऽस्तु ते। ॐ ऐं ह्रीं हनुमते रामदूताय त्र्यम्बकं मारुतिनन्दनाय श्रीरुद्रवीराय सर्वलोकदेवाय नमोऽस्तु ते। ॐ ऐं ह्रीं हनुमते रामदूताय त्र्यम्बकं मारुतिनन्दनाय श्रीरुद्रवीराय सर्वलोकदेवाय नमोऽस्तु ते। ॐ ऐं ह्रीं हनुमते रामदूताय त्र्यम्बकं मारुतिनन्दनाय श्रीरुद्रवीराय सर्वलोकदेवाय नमोऽस्तु ते। ॐ ऐं ह्रीं हनुमते रामदूताय त्र्यम्बकं मारुतिनन्दनाय श्रीरुद्रवीराय सर्वलोकदेवाय नमोऽस्तु ते। ॐ ऐं ह्रीं हनुमते रामदूताय त्र्यम्बकं मारुतिनन्दनाय श्रीरुद्रवीराय सर्वलोकदेवाय नमोऽस्तु ते। ॐ ऐं ह्रीं हनुमते रामदूताय त्र्यम्बकं मारुतिनन्दनाय श्रीरुद्रवीराय सर्वलोकदेवाय नमोऽस्तु ते। ॐ ऐं ह्रीं हनुमते रामदूताय त्र्यम्बकं मारुतिनन्दनाय श्रीरुद्रवीराय सर्वलोकदेवाय नमोऽस्तु ते। ॐ ऐं ह्रीं हनुमते रामदूताय त्र्यम्बकं मारुतिनन्दनाय श्रीरुद्रवीराय सर्वलोकदेवाय नमोऽस्तु ते। ॐ ऐं ह्रीं हनुमते रामदूताय त्र्यम्बकं मारुतिनन्दनाय श्रीरुद्रवीराय सर्वलोकदेवाय नमोऽस्तु
बिडाय सर्व